अघोरान्ना परो मन्त्रो नास्ति तत्त्वम् गुरो परम् दीक्षादानम् तवस्तीर्थम् ज्ञानैयागादिकाक्रियाः महिम्नस्तव पाठस्य कलान्नारन्ति षोडशीम् कुसुमदशननामः सर्वगन्नर्वराजः देवदेवस्य दासः सौ निजमहिम्नो भ्रष्ट एवास्य सवनामि तमाकारि दिव्य दिव्यम महीमना श्री महाकाली महालक्ष्मी महासरस्वती तुळजा भवानीय नमः विद्या बुद्धि धनैश्वर्यो पुत्र पौत्रादि सम्पदां पुष्पाञ्जलिं प्रदास्यामि देहि मे इच्छितं वरं श्री महाकाली महालक्ष्मी महासरस्वती तुळजा भवानीय नमः मंत्र पुष्पाञ्जलिं समर्पयामि नमस्तनोमि యాని కాని చాపాన్ని జన్మాంతర తాని తాని వినశ్య ప్రదక్షిణ పదే పదే అన్యత శరణం నాస్తి శరణం మమ తస్మాత్వో రక్ష రక్ష పరమేశ్వరో गतम पापम गतम दुखम गतम दारिद्रमे च आगता सुख संपत्ति पुण्याच तव दर्शना जयं दे यशो देशो पुत्रां देहि दे धनम दे सर्वकाश दे मे युत्या चनामोक्त्या तप पूजा क्रिया दिशु न्यूनम संपूर्णता याति सद्यो वंदे तमच्युत धना सूर्यो धनम वसु धनमिन्द्रो ब्रुहस्पतिर्वरुणन्दनमः श्रुते वै नतेय सोमम् पिब सोमम् पिबतु वृत्रः सोमन्दनस्य सोमिनो मयि तु सोमिनः न करोधो न च मात्सर्यम् न लोभो शुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे यावद् भूमण्डलम् दत्ते स तावत् तिष्ठति मेदिन्याम् सप्तति पुत्रपौत्रिकी देहान्ते परमम् स्थानै यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाय महामाय प्रसादताः महासरस्वती